पुत्राय धीमहि रामदूताय महते सुग्रीव सचिवाय च नमोस्तुते દાદાની ગોદમાં આરતી થઈ રહી છે. આપણે સૌ કોઈ ભાવથી પ્રેમથી આ આરતીમાં જોડાઈએ. મોબાઈલની ટોર્ચ લાઇટથી પણ આપણે દાદાની આરતીમાં જોડાશું. અને પાછળ હરિભક્તો ઊભા છે, એમને નિવેદન, બેસી જાઓ. रक्षसैन्यविमर्दाय नमस्तुभ्यं यशस्विने नमो हनुमते तुभ्यं लङ्कानगरदाहिने दशग्रीवसुतघ्नाय सीताशोकविनाशिने महायोगिन् सदा शुद्धान्तरात्मने सीतारामतिनित्याय नमस्ते चिरजीविने नमः कपिन्नते नित्यं सर्वरोगविनाशिने पिशाचाने रावणाभिता
महायोगिन् सदा शुद्धान्तरात्मने सीतारामतिविद्याय नमस्ते चिरजीविने नमः कपिन्नते नित्यं सर्वरोगविनाशिने भूतप्रेतपिशाचादि भवविद्रावणाभिद सैन्यविमर्दाय नमस्तुभ्यं यशस्विने नमो हनुमते तुभ्यं लङ्कानगरदाहिने दशग्रीवसुतघ्नाय सीताशोकविनाशिने कपिन्नते नित्यं सर्वरोगविनाशिने भूतप्रेतपिशाचादि भवविद्रावणाभिद
पवन सुत शुभ नमस्तुते महायोगी सदा शुद्धान्तरात्मने सीतारामतिरित्याय नमस्ते चिरजीविने नमः कपिन्नते नित्यं सर्वरोगविनाशिने भूतप्रेतपिशाचादि भवविद्रावणाभिद नमस्तुते महायोगी सदा शुद्धान्तरात्मने सीतारामतिरित्याय नमस्ते चिरजीविने नमः कपिन्नते नित्यं सर्वरोगविनाशिने भूतप्रेतपिशाचादि भवविद्रावणाभिद शुभ गाइए